या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता
नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु
सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता
नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु मा कूष्माण्डारूपेण संस्थिता नमस्तस्यै नमस्तोस्यै नमस्तस्यै नमो नमः।